ईपीजी पाठशालायां भवतां समेषां स्वागतमस्ति। अहं पंकजकुमार व्यासः हरियाणा संस्कृत विद्यापीठ बघोलायां व्याकरणविभागे सहायकाचार्यरूपेण अध्यापयामि व्याकरणशास्त्रं। भवतां कृते अत्र व्याकरणशास्त्रस्य अस्मिन् पत्रे तिङन्तप्रकरणमिति भवतां पाठ्यक्रमे अन्तर्भूतः। तत्र तिङन्तप्रकरणान्तर्गततया 8 पाठाः निर्धारिताः। तत्र अयं 7मः पाठः भवतां भवति। इतः प्राक्तने पाठे अस्माभिः यङ् विषये यङ् लुक् विषये नामधातु विषये पठितमासीत्। तस्य किञ्चित् स्मारणं कृत्वा अस्य पाठस्य विषये कथयिष्यामि। अस्मिन् पाठे तावत् अस्माभिः आत्मनेपद परस्मैपद भावकर्मप्रक्रिया विषये च ज्ञास्यते। एवं पूर्वस्मिन् पाठे यङ् विषये धातोः रेकाचो हलादेः क्रिया समभिहारे यङ् इति सूत्रेण यः यङ् प्रत्ययः विधीयते सः पौनः पुण्यार्थे भृशार्थे वा भवति। ततः यङ् लुक् अपि तस्मिन्नेव अर्थे विधीयते। केवलं कः विशेषः इत्युक्ते यङ् लुक् प्रक्रियायां यथा नाम्नैव ज्ञायते यङः लुक् भवति। यदा यङः लुक् भवति तदानीं ञित्वा अभावात् तत्र अनुदात्तञ्ञदात्मनेपदमिति त्वात् तत्र आत्मनेपदं न प्रवर्तते, तत्र परस्मैपदमेव भवति। एवं नामधातुः इत्युक्ते नाम नाम प्रातिपदिकघटितः यः धातुः सः नामधातुः इति व्यवहारः। तेन पुत्रम् आत्मनः इच्छति इत्यादि रीत्या तत्र सुपः आत्मनः क्यच् इति सूत्रेण क्यच् प्रत्ययः विधीयते। पुत्रीयति इति रूपं भवति। काम्यच् प्रत्ययः क्यश् प्रत्ययः क्यङ् प्रत्ययः णिच् प्रत्ययः एवं बहवः तत्र नामधातु प्रत्ययाः उक्ताः सन्ति। तेषां सर्वेषां विषये भवद्भिः पूर्वस्मिन् पाठे विस्तरेण ज्ञातमासीत्। अस्मिन् पाठे आत्मनेपद परस्मैपद अनन्तरं भावकर्म विषये च भवद्भिः ज्ञास्यते। तत्र आत्मनेपद प्रकरणम् इति पृथक्तया आरब्धमस्ति कौमुद्याम्। एवमेव परस्मैपद प्रकरणं पृथक्तया वर्तते। एवमेव भावकर्म प्रकरणं च वर्तते। भवताम् एवं जिज्ञासा स्यात् अत्र आत्मनेपद प्रकरणं परस्मैपद प्रकरणम् इति किमर्थम् आरब्धं, यतः भ्वादिप्रकरणे एव आरम्भे भवद्भिः इदं ज्ञातं। नाम लः परस्मैपदम् इति लकाराणां स्थाने ये तिबादेशाः भवन्ति तेषां परस्मैपदसंज्ञां विधाय तङानाम् आत्मनेपदम् इति तङ् प्रत्ययानाम् आत्मनेपदसंज्ञा नवप्रत्ययानां विहिता परिशेषात् पूर्वतन नवप्रत्ययानां परस्मैपदसंज्ञा विहिता वर्तते। तत्र धातोः परस्मैपद आत्मनेपद इति निर्णयः कथम् इत्युक्ते तत्र अनुदात्तञ्ञित आत्मनेपदं स्वरतेयित कर्तृभिप्राये क्रियाफले इत्यादिभिः सूत्रैः तत्र आत्मनेपद परस्मैपद व्यवस्था च उक्ता आसीत्। तथापि पुनः अत्र किमर्थम् आत्मनेपद परस्मैपद विषये प्रस्तावः क्रियते इत्युक्ते केषाञ्चन धातूनां तत्र यथा गमधातुः वर्तते। तत्र गमधातोः अधुना यदा समिति उपसर्गः पूर्वं प्रयुज्यते चेत् तदानीं संगतार्थे संगच्छते इति रूपम् आत्मनेपदे। यदा तु केवलं सम्यक् गच्छति इत्येव अर्थः तदानीं तु संगच्छति इत्येव प्रयोगः तत्र भवति इति अर्थविशेषं पुरस्कृत्य धातोः प्राग् यदि कश्चन उपसर्गः प्रयुज्यते चेत् तदानीं तत्र आत्मनेपदत्वं वा परस्मैपदत्वं वा विधीयते। एवमेव यथा रमधातुः वर्तते व्याङ् परिभ्यो रमः इति सूत्रेण तत्र रमधातोः वि इति उपसर्गः यदि पूर्वं वर्तते चेत् रमधातुः यथा यद्यपि आत्मनेपदे वर्तते तथापि अत्र परस्मैपदे प्रयुज्यते। तेन विरमति इत्यादि प्रयोगाः सिद्ध्यन्ति। एवं क्वचित् धातोः अकर्मकाच्च इत्येव आत्मनेपदं विधीयते। कुत्रचित् सकर्मकधातोरपि यदि अकर्मक विवक्षा वर्तते तस्मिन् समये तदानीमपि आत्मनेपदत्वं विधीयते इति सर्वं विस्तरेण अत्र भवन्तः ज्ञास्यन्ति। अनन्तरं भावकर्मप्रकरणविषयेपि अत्र सूच्यते। भावकर्मप्रक्रिया इत्युक्ते का इत्युक्ते लकर्मणि च भावे च कर्मकेभ्य इति सूत्रेण तत्र ये लकाराः विहिताः ते कर्तरि कर्मणि भावे च भवन्ति इति सूचितं। भावो नाम धात्वर्थः क्रियामात्रमिति उपलक्ष्यते। तेन भावः इत्युक्ते व्यापारमात्रवाचकत्वे तदानीं प्रयोगः भवति। एवञ्च कर्तरि अयं विशेषः कर्तरि प्रयोगः क्रियते चेत् तिप्रत्ययेन कर्ता विधीयते। कर्मणि प्रयोगः क्रियते चेत् तिबादि प्रत्ययैः
कर्म उच्यते। अतः तत्र प्रथमा सिद्ध्यति। भावे तु कर्म न भवति, केवलं भावो नाम धात्वर्थमात्रं क्रियामात्रम् उच्यते इति कारणात् अकर्मकधातुभ्यः भावप्रत्ययः भवति। सकर्मकधातुभ्योऽपि यदा अकर्मकविवक्षा वर्तते नाम कर्मणः विवक्षा नास्ति तदानीमपि केवलं व्यापारमात्रस्य विवक्षायां भावे लकारः विधीयते। तेन यथा रामेण गम्यते इति, तत्र ग्रामः गम्यते अथवा अन्यत्र गम्यते इति विवक्षा यदा कर्मणः नास्ति तदानीं भावे अयं प्रयोगः सिद्ध्यति। एवं रामेण आस्यते इति अकर्मकधातुः वर्तते, आसधातुः, आस उपवेशने, तत्रापि भावे लकारः सिद्ध्यति, यतोहि तत्र व्यापारमात्रं क्रियामात्रं तत्र द्योत्यते इति कारणात्। एवञ्च अस्मिन् पाठे भवन्तः आत्मनेपदविशेषान्, परस्मैपदविशेषान्, अनन्तरं भावकर्मविशेषान् च ज्ञास्यन्ति इति कृत्वा एकैकस्य क्रमशः निरूपणं भवतां पुरतः अधुना क्रियते। तत्र आत्मनेपदपरिचयः। अनुदात्तं यत आत्मनेपदं तङानावात्मनेपदमिति सूत्राभ्याम् आत्मनेपदसंज्ञा विहिता। सैव संज्ञा अर्थविशेषपुरस्कारेण धातुविशेषपुरस्कारेण च स्थलान्तरेष्वपि विहिता इति कारणात् तद्विधायकानि सूत्राणि च अष्टाध्याय्यां प्रथमाध्यायस्य तृतीयपादे पठितानि। तेषामत्र विवरणं दीयते। भावकर्मणोः इति लकाराः यदा भावे अर्थे कर्मणि अर्थे वा भवन्ति तदा तस्य आत्मनेपदम् इति संज्ञा भवति। भावे नाम बभूवे इत्यादि, कर्मणि अनुबभूवे इत्यादि। कर्तरि कर्म व्यतिहारे अत्रापि कर्मशब्दः क्रियायां शक्तः, क्रियायाः विनिमयः यत्र द्योत्यते तत्र कर्तृर्थे विद्यमानस्यापि लकारस्य आत्मनेपदसंज्ञा भवति। उदाहरणं भवति व्यतिलुनीते। अन्यस्य योग्यं लवनम् अन्यः करोति इति तदर्थः। व्यति इति उपसर्गसङ्घादादेव तदर्थे सिद्धे दाढ्याय पुनः अनेन सूत्रेण आत्मनेपदविधानं कृतं। भावकर्मणोः इति पूर्वसूत्रे अर्थद्वये आत्मनेपदं विधाय पृथक् सूत्रारम्भसामर्थ्यात् एव पुनर्विधिः कर्तृर्थे इत्यर्थसिद्धे पुनः कर्तरि इति कर्तृग्रहणम् उत्तरसूत्रेषु अनवृत्त्यर्थम्। ततः अन्यत् सूत्रमस्ति न गतिहिंसार्थेभ्यः क्रिया विनिमये द्योत्येपि गत्यर्थहिंसार्थाभ्यां धातुभ्यां परस्य लकारस्य आत्मनेपदसंज्ञा न भवति। उदाहरणमत्र व्यतिगच्छन्ति, व्यतिघ्नन्ति इति। एवमेव इतरेतर अन्योन्यपदाच्च इति सूत्रेणापि इतरेतर अन्योन्य परस्पर इति उपपदेष्वपि पूर्वविषये आत्मनेपदसंज्ञा न भवति। यथा इतरेतर अन्योन्य परस्परस्य वा व्यतिलुनन्ति। अनन्तरं सूत्रमस्ति नेर्विषः। नि इति उपसर्ग पूर्वक विषधातोः परस्य लकारस्य आत्मनेपदसंज्ञा भवति कर्तृर्थे। यथा निविशते, अत्र अर्थनैरपेक्षेण केवलं धातुविशेषं पुरस्कृत्य आत्मनेपदसंज्ञा विहिता वर्तते। एवं परिव्यवेभ्यः क्रियः, परि वि अव इति त्रिभ्यः उपसर्गेभ्यः परस्य क्रियधातोः आत्मनेपदसंज्ञा भवति कर्तृर्थे। उदाहरणं भवति परिक्रीणीते, विक्रीणीते, अवक्रीणीते इति। क्रियधातोः यकारस्य इत्संज्ञावशादेव स्वरितयितः कर्तृभिप्राये क्रियाफले इति सूत्रेण क्रियाफलं कर्तृभिप्रेतं चेत् आत्मनेपदसंज्ञा, अन्यथा परस्मैपदसंज्ञा इति विकल्पे सिद्धे पुनः सूत्रकरणात् कर्तृभिप्रेते क्रियाफले अन्यत्रापि एतदुपसर्गयोगे आत्मनेपदमेव न परस्मैपदमिति सूचितम्। अनन्तरं सूत्रमस्ति विपराभ्यां जे इति। विपर इति उपसर्गाभ्यां परः यो जी धातुः ततः परस्य आत्मनेपदसंज्ञा भवति कर्तृर्थे। यथा विजयते, पराजयते इति। अनन्तरं क्रीडो अनुसंपरिभ्यश्च, अनुक्रीडते, संक्रीडते, परिक्रीडते इति उदाहरणानि। समवप्रविभ्यस्थः, सम अव प्रवि इति उपसर्गेभ्यः स्था धातोः परस्य आत्मनेपदं भवति। संतिष्ठते, अवतिष्ठते, प्रतिष्ठते, वितिष्ठते इत्यादीनि उदाहरणानि। अत्र सर्वत्रापि प्रक्रिया यथा तत्र आत्मनेपदप्रक्रियाः सूचिताः एतधातु इत्यादि विषये तद्वत् ज्ञातव्या। तस्मात् प्रक्रिया अत्र नोच्यते। अर्थविशेषे आत्मनेपदसंज्ञा आङ्गः प्रतिज्ञायाम् उपसङ्ख्यानम् इति वार्तिकम्। तत्र आङ् इति उपसर्गपूर्वकात् स्था धातोः आत्मनेपदसंज्ञा। यथा शब्दं नित्यमातिष्ठते इति उदाहरणम्। एवं प्रकाशनस्थेयाख्ययोश्च इति सूत्रेण तत्र प्रकाशनम् इत्यनेन ज्ञापनमित्युच्यते। स्थेयो नाम विवादपदनिर्णेता इति। तदर्थयोः केवलस्थाधातोरपि आत्मनेपदसंज्ञा भवति। उदाहरणं भवति गोपी कृष्णाय तिष्ठते, स्वाशयं प्रकटयति इति तदर्थः। संशयकरणादिषु तिष्ठते यः इति संशयं प्राप्य करणादिषु विवादनिर्णेतृत्वम् आश्रयति इति तदर्थः। उदो अनूर्ध्वकर्मणि इति सूत्रम्। ऊर्ध्वक्रिया भिन्ने अर्थे
उद इत्युपसर्गपूर्वकात् स्था धातोः परस्य आत्मनेपदं भवति कर्तृर्थे। उदाहरणं मुक्तौ उत्तिष्ठते, अनूर्ध्वकर्मणि इति उक्तत्वात् पीठाद् उत्तिष्ठति इत्यादौ न आत्मनेपदम्। अनन्तरम् अकर्मकाच्च इति। अत्र उप इति उपसर्गपूर्वकात् स्था धातोः आत्मनेपदं भवति कर्तृर्थे। धातुः अकर्मकश्चेत्, यथा भोजनकाले उपतिष्ठते, भोजनकाले सन्निहितो भवति इति। उद्विद्भ्यां तपः, उत् वि इति उपसर्गाभ्यां पूर्वः तपधातुः तस्य आत्मनेपदं भवति कर्तृर्थे। धातुः अकर्मकश्चेत् उत्तपते, वितपते इत्यादि। आंगो यमहनः इति सूत्रेण आयच्छते, आहते इत्यादि स्थले आत्मनेपदं विधीयते। समोगम ऋच्छिभ्याम्, अत्र सम इति उपसर्गपूर्वक गम धातोः ऋच्छ धातुः इति यदा वर्तते ततः परस्य आत्मनेपदसंज्ञा भवति कर्तृर्थे। धातुः अकर्मकश्चेत्। उदाहरणं संगच्छते, संरुच्यते इति। तथा विद प्रच्छ सुरु धातूनामपि आत्मनेपदसंज्ञा पूर्वोक्तार्थे, यथा संवित्ते, संप्रच्छते, संस्वरते। अत्र सर्वत्रापि हन गम इत्यादौ अकर्मकता कथम् इति प्रश्नः। तथा ये स्थादयः स्वतः अकर्मकाः तेषां विषये अकर्मकाः इति विशेषणं किमर्थम् इति प्रश्नः। तस्य सर्वस्यापि समाधानं धातोरर्थान्तरे वृत्तेः धात्वर्थेनोपसंग्रहात् प्रसिद्धेरविवक्षातः कर्मणो कर्मिका क्रिया इति। यथा अत्र उदाहरणं नदी वहति, वह धातोः प्रापणमिति अर्थः। स एव अर्थः स्यन्दनरूपेऽन्यस्मिन् अर्थे वर्तते इति कृत्वा अत्र धातोरर्थान्तरे वृत्तेः इति हेतुस्सङ्गतिरिति। वह धातोः अकर्मकत्वं, जीवति, नृत्यति इत्यादौ जीवधातोः प्राणधारणः, नृतिधातोः गात्रविक्षेपः अर्थः उभयत्रापि कर्मणः धात्वर्थे एव अन्तर्भूतत्वात् बाह्यकर्मणः आकाङ्क्षा न वर्तते इति कृत्वा धात्वर्थेनोपसंग्रहात् इति द्वितीयः हेतुः सङ्गति। मेघो वर्षति इत्यादौ वर्षणकर्मणो जलस्य प्रसिद्धत्वात् अकर्मकत्वं, हितान्नयः संशृणुते स किं प्रभुः इत्यादौ संश्रवणे कर्मणः हितस्य कर्मत्वेन अविवक्षया अकर्मकत्वम्। एवञ्च हन गम्यादीनामपि अस्मिन् अकर्मकाधिकारे पठितानाम् अर्थान्तरवृत्तित्वात् अकर्मकता इति ज्ञातव्यम्। एवमेव क्रुधातोः आत्मनेपदसंज्ञा अर्थविशेषे प्रदर्शिता, यथा गन्धनावक्षेपणसेवन साहसिक्य प्रतियत्न प्रकथनोपयोगेषु क्रयः इति। एतेषु अर्थेषु क्रयधातोः आत्मनेपदसंज्ञा भवति। गन्धनं नाम हिंसा उत्कुरुते सूचयति, सूचनात् प्राणवियोगानुकूलव्यापारः जायते, अतः सा हिंसैव। अवक्षेपणं नाम भर्त्सनं, शेनो वर्तिकामुदा कुरुते भर्त्सयति इत्यर्थः। सेवनं नाम हरिमुपकुरुते, हरिम् उपकुरुते नाम सेवते इत्यर्थः। साहसिक्य परदारान् प्रकुरुते इत्युक्ते सहसा प्रवर्तते। एवं प्रतियत्नः, प्रतियत्नो नाम गुणाधानम्, एधोदकस्य उपस्कुरुते गुणमाधत्ते इति। गाथाः प्रकुरुते प्रकथयति इत्यर्थः। शतं प्रकुरुते धर्मार्थं विनियुङ्क्ते इत्यर्थः। अधेः प्रहसने प्रहसनार्थकात् अध्युपसर्गकात् धातोः क्रयधातोः आत्मनेपदं भवति। उदाहरणं शत्रुमधिकुरुते क्षमते अभिभवति इति वा। वेह शब्दकर्मणः वि इति उपसर्गपूर्वकात् क्रयधातोः आत्मनेपदं भवति शब्दस्यैव क्रियायां कर्मत्वे। उदाहरणं स्वरान् विकुरुते उच्चारयति इत्यर्थः। एवं नीयधातोः अर्थविशेषेषु आत्मनेपदसंज्ञा विधायकानि सूत्राणि। सम्माननोत्सञ्जन आचार्यकरण ज्ञान भूति विगण अनव्ययेषु नियः। येषु अर्थेषु नीधातोः आत्मनेपदं भवति। उदाहरणं शास्त्रे नयते, शास्त्रस्य सिद्धान्तं स्वशिष्येभ्यः प्रापयति, तेन शिष्यसम्माननं फलम्। उत्सञ्जने दण्डमुन्नयते, उत्क्षेपणं करोति, माणवकम् उपनयते, विधिना आत्मसमीपं प्रापयति इत्यर्थः। उपनयनपूर्वेण अध्यापनेन हि उपनेतरि आचार्यत्वं क्रियते, ज्ञाने तत्त्वं नयते निश्चिनोति इत्यर्थः। कर्मकरान् उपनयते, भृतिदानेन स्वसमीपं प्रापयति इत्यर्थः। विगणनं ऋणादेः निर्यातनं करे विनयते, राज्ञे देयं भागं परिशोधयति इति। धर्मार्थं विनियुङ्क्ते शतं विनयते इति। एवं वदधातोः विषये अधुना सूच्यते। भासनोपसंभाषा ज्ञान यत्न विमत्युपमन्त्रणेषु वदः। एषु अर्थेषु वदधातोः आत्मनेपदं भवति। शास्त्रे वदते भाषमानो ब्रवीति इति। उपसंभाषा
नाम उपसान्त्वनं भृत्यानुपवदते सान्त्वयति इत्यर्थः। ज्ञाने शास्त्रे वदते, यत्ने नाम क्षेत्रे वदते इति। विमतौ तावत् क्षेत्रे विवदन्ते, उपमन्त्रणं नाम उपवदते प्रार्थयते इत्यर्थः। व्यक्तवाचां समुच्चारणे मनुष्यादीनां संभूय उच्चारणे अर्थे वदधातोः आत्मनेपदं भवति यथा संप्रवदन्ते ब्राह्मणाः। अनन्तरं विभाषा विप्रलापे इति। विरुद्धोक्ति रूपे व्यक्तवाचां मनुष्याणां समुच्चारणे आत्मनेपदं विकल्पेन भवति। उदाहरणमत्र विप्रवदन्ते, विप्रवदन्ति वा वैद्याः, दानश्च सा चेत् चतुर्थ्यर्थे इति। संपूर्वकात् दानधातोः आत्मनेपदं भवति तत्क्रियासाधनभूतस्य चतुर्थ्यर्थे तृतीया विभक्ति कृता चेत्। यथा दास्या संयच्छते चतुर्थी विभक्त्यर्थे तृतीया पाणिनिना केनापि सूत्रेण न विहिता किन्तु सा अनेन ज्ञाप्यते, तदेवोक्तं वार्तिककारेण अशिष्टव्यवहारे दानः प्रयोगे चतुर्थ्यर्थे तृतीया वाच्या दास्या संयच्छते कामुकः इति। अनन्तरं भुजोनवने, भुजोनवने इति सूत्रेण भुजधातोः अर्थद्वयं वर्तते, पालनम् अभ्यव्यवहारश्च। अभ्यवहारो नाम भोजनं, तत्र पालनभिन्ने अर्थे आत्मनेपदं भवति यथा ओदनं भुङ्क्ते इत्यादि। ततः सूत्रं वर्तते नेर्णौ यत्कर्मणौ चेत् सकर्ता अनाध्याने इति। निजन्तस्य धातोः आत्मनेपदं भवति सः धातुः अनिजन्तस्थले यां क्रियां बोधयति तामेव क्रियां निजन्तेऽपि बोधयति चेत्, तथा अनिजन्ते यत् कर्मकारकं तन्निजन्ते कर्तृकारकं भवति चेत् सूत्रे कर्मशब्दस्य तन्त्रेण उच्चारणम् एकस्य क्रिया इत्यर्थः, अन्यस्य तु कर्मकारकम् इत्यर्थः। आध्यानम् इत्युक्ते आध्यानभिन्ने अर्थे, अनाध्यान इत्युक्ते आध्यानभिन्ने अर्थे एव अस्य सूत्रस्य प्रवृत्ति। आध्यानं तु उत्कण्ठापूर्वकं स्मरणम् इति। अत्र उदाहरणमस्ति भवं भक्ताः पश्यन्ति, नाम भक्तकर्तृकं भवकर्मकं दर्शनम् इति। भक्ताः भवं दर्शनविषयी कुर्वन्ति इत्यर्थः। उपर्युक्त प्रयोगे कर्मणः यः व्यापारः तस्यैव धात्वर्थविवक्षायां भवः पश्यति इति वाक्यं। भवः स्वयमेव दर्शनविषयो भवति इत्यर्थः। अयं कर्मकर्तृप्रयोग एव, किन्तु अत्र कर्मवद्भावः न भवति दर्शनस्य कर्तृस्थक्रियात्वात्। कर्मस्थक्रियाणामेव कर्मवद्भावः इत्युक्तत्वात् इदानीम् अस्मिन् वाक्ये प्रेरणांश विवक्षायां हेतुमति च इति सूत्रेण धातोः णिच् प्रत्यये कृते दर्शयन्ति भवं भक्ताः, अत्र भवः दर्शनविषयः यथा स्यात् तथा भवं भक्ताः प्रेरयन्ति इत्यर्थः। पूर्वोक्तवाक्ये यः प्रेरणांशः वर्तते तं त्यक्त्वा कर्मणः एव यत्नः ण्यन्तेन उच्यते चेत् तदा दर्शयते भवः इति वाक्यं। दर्शयते भव इत्यस्य भवः दर्शनविषयो भवति इत्यर्थः। अत्र चत्वारि वाक्यानि आगतानि। किमस्य सूत्रस्य उदाहरणम् इत्युक्ते पश्यन्ति भवं भक्ताः भवः पश्यति, दर्शयन्ति भवं भक्ताः भवः दर्शयति इति। अत्र प्रथमतृतीयवाक्ययोः द्वितीयचतुर्थयोश्च समानः अर्थः। अत्र प्रथमतृतीयवाक्ययोः प्रथमस्य अणिजन्तत्वं तृतीयस्य निजन्तत्वम् उभयत्रापि क्रिया समाना, किन्तु अणिजन्ते यत् कर्मकारकं निजन्ते तत् कर्तृकारकं नास्ति। द्वितीयतृतीययोः वाक्ययोः अणिजन्ते यत् कर्मकारकं निजन्ते तत् कर्तृकारकं वर्तते, तथापि उभयत्रापि क्रिया समाना नास्ति, अतः तृतीयं वाक्यं नोदाहरणम्। तथा द्वितीयचतुर्थवाक्ययोः द्वितीयस्य अणिजन्तत्वं चतुर्थस्य अणिजन्तत्वम् उभयत्रापि क्रिया समाना। अणिजन्ते यत् कर्मकारकं तन्निजन्ते कर्तृकारकं नास्ति, किन्तु प्रथमवाक्ये अणिजन्ते यत् कर्मकारकं तन्निजन्ते चतुर्थवाक्ये कर्तृकारकं वर्तते, अतः चतुर्थवाक्यं द्वितीयवाक्येन अणिजन्तेन सह समानक्रियं वर्तते। तथा प्रथमवाक्ये यत् कर्मकारकं तदस्मिन् वाक्ये कर्तृकारकं च वर्तते, अतः तदेव अस्य सूत्रस्य उदाहरणं भवितुमर्हति। एते नियमाः सर्वेपि कर्तृर्थे लकारस्य प्रयोगे एव इति स्मर्तव्यम्। एवं रूपेण केचन नियमाः उपदर्शिताः। आत्मनेपदविषये सम्प्रति परस्मैपदविशेषाः केचन सन्ति, ते कथ्यन्ते। तत्र सूत्रमस्ति अनूपराभ्यां क्रयः। अनूपर इति उपसर्गद्वयपूर्वकात् क्रयधातोः कर्तृगामिनी क्रियाफलेपि परस्मैपदं भवति। उदाहरणम् अनुकरोति, पराकरोति। अत्रापि कर्तृर्थे एव विशेषः, भावकर्मार्थयो तु आत्मनेपदमेव। अभि प्रत्यतिभ्यः क्षिपः इति सूत्रमन्यद्वर्तते। तत्र अभि प्रति अति इति एतत् उपसर्गत्रयं यदा क्षिपधातोः वर्तते पूर्वं, तदा क्षिपप्रेणे इति धातोः परस्मैपदसंज्ञा भवति। अभिक्षिपति इत्याद्युदाहरणानि। व्याङ्परिभ्यो रमः इत्यत्र वि आङ् परि इति उपसर्गेभ्यः परस्य रमधातोः
परस्मैपदं भवति। उदाहरणं विरमति, आरमति, परिरमति इति। एवम् उपाच्य इति अन्यत् सूत्रमस्ति। उपाच्य इति सूत्रेपि उप इति उपसर्गपूर्वकरमधातोः परस्मैपदं भवति उपरमति इति। निजन्तस्थले आत्मनेपदपरस्मैपद इति उभयोः आत्मनेपदपरस्मैपदयोः वैकल्पिकत्वं। निचश्च इति सूत्रेण कर्तृभिप्राये क्रियाफले आत्मनेपदम् अन्यत्र परस्मैपदम् इति उत्सर्गतः नियमः कृतः वर्तते, तदपवादः उक्तः अत्र। अर्थात् कदाचित् निजन्तेऽपि परस्मैपदमेव आत्मनेपदमेव इति सूत्रं च अत्र वर्तते। बुध युध नश जनेङ् पृ द्रु सृभ्योणेः। एवञ्च बुध युध नश जन इङ् पृ द्रु सृ इति धातूनां निच्प्रत्यये कृते परस्मैपदं भवति। यथा बोधयति, पद्मं, योधयति, नाशयति, दुःखं जनयति, सुखं, अध्यापयति शिष्यम्, एवं अन्यान्यपि। अणावकर्मकात् चित्तवत् कर्तृकात् इति अन्यदेकं सूत्रं। तत्र चित्तवत् कर्तृकः नाम चित्तवान् नाम मनुष्यः, तत्कर्तृकः इति। निच् प्रत्ययकरणात् पूर्वं यः धातुः अकर्मकः मनुष्यकर्तृकश्च तस्मात् निच् प्रत्यये कृते परस्मैपदप्रत्ययाः भवन्ति। उदाहरणमत्र शेते कृष्णः तं गोपी शाययति। अत्र अण्यन्ते अकर्मकः धातुः शीङ् धातुः इति सा क्रिया चित्तवत्कर्तृक इव तस्याः अण्यन्ते परस्मैपदप्रत्ययाः भवन्ति। अन्यदेकं सूत्रं न पादं म्याङ् म्याङ् सपरि मुहुरुचि नृति वदवसः इति। एभ्यः ण्यन्तेभ्यः परस्मैपदं न भवति इति। उदाहरणं पा दमि आङ्यम् आङ्यस् परिमुह रुचि नृति वद वस् येषां धातूनां ण्यन्तानां परस्मैपदं न भवति। पाययते, दमयते इत्यादीनि उदाहरणानि। इत्येतावता परस्मैपदविशेषाः अपि भवद्भिः ज्ञाताः, एवञ्च आत्मनेपदविशेषाः परस्मैपदविशेषाश्च सम्पन्नाः। अतः परं भावकर्मप्रक्रियाविषये उच्यते। तत्र लःकर्मणि च भावे च कर्मकेभ्यः इति सूत्रं, तेन सूत्रेण लकाराः सकर्मकधातुभ्यः कर्तरि कर्मणि च भवन्ति, अकर्मकेभ्यस्तु भावार्थे कर्मार्थे च भवन्ति इत्युक्तम्। अत्र तावत् च इति यः पठितः वर्तते चकारः, तेन चकारेण कर्तरीकृत इति सूत्रात् चकारः कर्तरी इति पदम् अनुकृष्यते। एवञ्च लकारः यदा भावार्थे कर्मार्थे वा भवति तदानीं प्रयोगव्यवस्था कथमिति किञ्चिदत्र परिशीलनीयमस्ति। यद्यपि तत्र अनेन सूत्रेण कर्तरि कर्मणि भावार्थे च लकाराः भवन्ति इत्युक्तमेव, तथापि प्रयोगव्यवस्था कथम् इति अत्र जानीमः। भावः इत्युक्ते क्रिया नाम धात्वर्थः इति अर्थः। तिङन्तेन क्रियामात्रे उक्ते तत् भावे प्रयुक्तम् इति व्यवहारः। सा च क्रिया धातुना उच्यते। तस्य शुद्धस्य प्रयोगाभावात् प्रयोगार्हता साधनाय लकाराः क्रियन्ते। लकारोपि तमेव अर्थम् अनुवदति। अत्र युष्मत् अस्मत् शब्दाभ्यां सह एकार्थबोधकत्वं नास्ति इत्यतः मध्यमपुरुष उत्तमपुरुषौ न वर्तेते। लकारवाच्यक्रियायाः एकत्वात् असत्वरूपत्वाच्च सर्वदा एकवचनमेव एकवचनस्य संख्यापेक्षाभावरूप औत्सर्गिकत्वात्। तस्मात् कर्मणि प्रयोगः यदा भवति तदानीं लकारस्य कर्मार्थः तदा तत्तद्वचनं पुरुषाधिकं भवत्येव। यथा मया ग्रन्थः पठ्यते, मया ग्रन्थाः पठ्यन्ते इति पुरुषवचनव्यवस्था भवति। मया त्वं दृश्यसे इति वक्तव्यम् अनया रीत्या। यदा तु भावमात्रम् उच्यते तदानीं मया पठ्यते इति तावदेव। भावकर्मणोः अर्थयोः लकारप्रयोगे केचन विशेषाः तदधुना सूच्यन्ते। भावकर्मणोः इति सूत्रं, भावकर्मणोः इति सूत्रेण भावार्थे कर्मार्थे च वाच्ये लकारस्य आत्मनेपदसंज्ञा भवति। सार्वधातुके यक् इति सूत्रेण कर्तृर्थे सार्वधातुकप्रत्ययेषु परेषु यथा कर्तरि शप् इति सूत्रेण शप् विकरणप्रत्ययः भवति, तथा अत्र सार्वधातुके यक् इति सूत्रेण भावार्थे कर्मण्यर्थे च यक् इति विकरणप्रत्ययः भवति। उदाहरणम् अस्ति भावे भूयते। भूधातोः भावार्थे वर्तमाने लट् इति सूत्रेण लट्लकारे, भावकर्मणोः इति सूत्रेण लकारस्य आत्मनेपदसंज्ञायां वचनविशेषविवक्षा भावात् औत्सर्गिक एकवचनविवक्षायां शेषे प्रथमः इति सूत्रेण यत्र अर्थविशेष अनपेक्षा तत्र प्रथमपुरुषविधानात् प्रथमपुरुषे तिप्तज्जि इत्यादिना लकारस्य तप्रत्यये तस्य ङित्वात्
तिङ्त्वात् तिङ्क्षित् सार्वधातुकम् इति सूत्रेण सार्वधातुकसंज्ञा सार्वधातुके यग् इति सूत्रेण यङ्विकरणप्रत्यये तस्य कित्वात् सार्वधातुकार्वधातुकयो इति सूत्रेण प्राप्तस्य गुणस्य किङिति च इति सूत्रेण निषेधे च कृते भूयत इति स्थिते टितात्मनेपदानां टेरे इति सूत्रेण एत्वे कृते भूयते इति रूपं सिद्धं भवति। भूधातोः अकर्मकत्वात् न कर्मणि प्रयोगः। ततः अपरः विशेषः वर्तते चिण्वद्भावः। स्यसिच् स्यूट् तासिषु भावकर्मणोरुपदेशे अज्जनग्रहदृशां वा चिण्वदिच्च इति सूत्रम्। उपदेशे योज् तदन्तानां हन् ग्रह दृशधातूनां च चिण् प्रत्यये परे यथा अंगकार्यं भवति तथा स्या सिच् सियुट् तास् प्रत्ययेषु परेष्वपि अंगकार्यं विकल्पेन भवति। तेषां प्रत्ययानाम् इडागमोऽपि भवति भावकर्मणोः अर्थयोः। तत्र स्य विकरणप्रत्ययः स्यतासील् लृटोः इति सूत्रेण विहितः। लृट् लुङ्लकारयोः विहितः भवति सः। सिच् चिलि लुङि इति सूत्रेण लुङ्लकारस्य चिलिविकरणप्रत्ययः तस्य स्थाने यः आदेशः सिच् इति सः गृह्यते। सियुट् तावत् लिङ्गः सियुट् इति सूत्रेण लिङ्लकारस्य सियुट् विहितः सः। अनन्तरं तास् तावत् स्यतासिल् लुटोः इति सूत्रेण तास् इति विकरणप्रत्ययः लुट्लकारस्य विहितः सः। एवं चतुर्षु परेषु चिण् प्रत्यये परे यानि कार्याणि विहितानि तानि भवन्ति। तद्यथा चिण् प्रत्ययस्य णित्वात् वृद्धिः चिणोलुग् इति सूत्रेण चिण् प्रत्ययात् परस्य तशब्दस्य लोपः इत्यादि। अनन्तरं सूत्रमस्ति चिण् भावकर्मणोः। भावकर्मणोः अर्थयोः यः लुङ्लकारः तस्य चिलिप् प्रत्ययः तस्य स्थाने चिणादेशः भवति। उदाहरणम् अभावी इति। अत्र प्रक्रियां किञ्चित् पश्यामः संक्षेपेण। भू लुङ् इति स्थिते अडागमे तप्रत्यये अभूत् इति जाते चिलिलुङ्गि इति सूत्रेण चिलिप् विकरणप्रत्यये तस्य स्थाने अनेन सूत्रेण चिणादेशे अनुबन्धलोपे अभूइ त इति जाते चिण् प्रत्ययस्य णित्वात् अचोण्यति इति सूत्रेण वृद्धौ कृतायाम् अभौ ईत इति जाते आवादेशे चिणौ लुक् इति सूत्रेण चिण् प्रत्ययात् परस्य तशब्दस्य लुकि कृते अभावी इति रूपं सिद्ध्यति। कर्मणि प्रयोगे उदाहरणम् अनुभूयते आनन्दः चैत्रेण त्वया मया इति। अत्र द्विवचनादिकं वर्तते अनुभूयते अनुभूयन्ते इत्यादिकं। तास् प्रत्ययविषये तु अनुभाविता अनुभविता स्य अनुभविष्यते अनुभविष्यते। लुङ्लकारे अन्वभावी इति उदाहरणं। भूधातोः स्वतः अकर्मकत्वेपि उपसर्गेण धात्वर्थो बलादन्यत्र नीयते इति वचनात् अनु इति उपसर्गसंयोगात् अनुभवरूपार्थबोधकत्वं वर्तते। तस्मात् तत्र अनुभूयते सुखं दुःखम् इत्यादीनि रूपाणि सिद्ध्यन्ति। एवं प्रयोगाश्च वर्तन्ते। तपोनुतापे च इति सूत्रात् तपधातोः लुङ्लकारे चिलिप्रत्ययस्य चिणादेशः न भवति। तत्र अन्वतप्त इत्यादीनि उदाहरणानि। आतो युक् चिण् कृतोः इति सूत्रात् चिण् प्रत्यये परे आकारान्त धातूनां युगागमः भवति। यथा दायिता दाता दायिष्यते दास्यते दायिशिष्ट दासिष्ट इति। अदायि इति लुङ्लकारे रूपम्। अनन्तरं नोद्दातोपदेशस्य मान्तस्य अनाचमेः इति सूत्रात् चिण् प्रत्यये परे उपदेशे उदात्तवर्णयुतानां धातूनां मकारान्तानाम् उपधायाः वृद्धिः न भवति। चमधातु विषये अयं निषेधः न भवति। अशमि अदमि इत्यादीनि उदाहरणानि अत्र वर्तन्ते। एतावता अयं पाठः यः भवतां कृते आत्मनेपदविशेषान् परस्मैपदविशेषान् भावकर्मविशेषान् च अधिकृत्य अध्यापितः सः सम्पूर्णतामगात्। अधुना तावत् भवतां कृते सर्वस्यापि अस्य पाठस्य संक्षेपेण सारः कथ्यते। तेन भवतां श्रुतस्य विषयस्य दृढीकरणं भविष्यति। यद्यपि आत्मनेपद व्यवस्था परस्मैपद व्यवस्था तङानावात्मनेपदम् अनुदात्तङितात्मनेपदम् इत्यादि सूत्रैः विहिता वर्तते सामान्यतया। तथापि तत्र यदा उपसर्गवशात् अर्थविशेषे वा एकस्यैव धातोः अर्थान्तरे वा यदा प्रयोगः क्रियते तदानीं तावत् तत्र आत्मनेपदत्वं वा परस्मैपदत्वं वा विधीयते तत्तद् विशेषसूत्रैः। यथा तत्र उदाहरणम् उक्तम् अस्माभिः संगतार्थे समोगमऋच्छिभ्याम् इति सूत्रेण समिति उपसर्गपूर्वकात् गमधातोः आत्मनेपदत्वं विधीयते संगतार्थे। तथा च संगच्छते इति रूपं तत्र सिद्ध्यति। एवं कुत्रचित् अकर्मकाच्च इत्यनेन आत्मनेपदत्वं विधीयते। यदा धातुः सकर्मकः तदानीमपि तत्र कर्मणः विवक्षा नास्ति तदानीम्। एवमेव केषाञ्चन धातूनां तत्र विशेषाः उक्ताः अर्थविशेषान् पुरस्कृत्य आत्मनेपदत्वं परस्मैपदत्वं वा विधीयते।
यथा विजयते पराजयते इत्यत्र विपराभ्यां जयः इति सूत्रेण उपसर्गवशादेव तत्र आत्मनेपदत्वं विधीयते। अन्यथा जयति इति रूपं भवति इति भवद्भिज्ञायते, तत्र विपरा इति उपसर्गः योज्यते चेत् आत्मनेपदं भवति इति। एवमेव अन्यत्र परस्मैपदे तावत् अनुकरोति इति रूपं, तत्र परस्मैपदे तावत् वस्तुतः कृधातु उभयपदी वर्तते, तथापि यदा अनु इति उपसर्गः योज्यते तदानीं परस्मैपदे एव प्रयोक्तव्यम् इति नियमः तत्र कल्पितः। एवमेव रमधातुः यद्यपि आत्मनेपदे वर्तते तथापि व्याङ् परिभ्यो रमः इति सूत्रेण वि आङ् परि इति उपसर्गेभ्यः परस्य रमधातोः परस्मैपदसंज्ञा विधानात् विरमति, आरमति, परिरमति इत्यादीनि। एवम् उपाच्य इति सूत्रं तेन उपरमति इति उदाहरणानि तत्र संगतानि भवन्ति। अनया रीत्या आत्मनेपदविशेषाः परस्मैपदविशेषाः उक्ताः। ततः भावकर्मविषये अपि अस्माभिः अस्मिन् पाठे पठितं। तत्रापि संग्रहेण कथयामि। भावो नाम धात्वर्थः इत्युक्ते क्रियामात्रं। क्रिया तावत् धातुना उच्यते, तस्मात् क्रियया नाम यदुच्यमानमस्ति व्यापारमात्रम् इति, तस्मिन् अर्थे अस्माभिः तदेव उक्तं तत्र भूषणसारेपि व्यापारो भावना सैव सैवोत्पादना सैव च क्रिया इति। एवञ्च तदधिकृत्य अत्र भावमात्रं यदा उच्यते तदानीं भावे वाच्ये भावे प्रयोगः विधीयते, नाम लकारः विधीयते। यद्यपि तत्र लक्कर्मणि च भावे चाकर्मकेभ्य इति सूत्रेण लकाराः कर्तरि कर्मणि भावे च विहिताः, तथापि तत्र भावे यदा प्रयोगः क्रियते तदानीं धातोः नाम क्रियायाः एव वाचकत्वात् तत्र कर्मणः विवक्षा नास्ति, तस्मात् तेन भूयते इत्यादीनि रूपाणि तत्र भवन्ति। सकर्मकधातुभ्योऽपि यदा कर्मणः विवक्षा नास्ति केवलं भावविवक्षा वर्तते तदानीं तेन गम्यते इत्यादि प्रयोगाः तत्र क्रियन्ते। अनया रीत्या आत्मनेपद परस्मैपद भावकर्म विषये भवतां कृते अत्र अध्यापितं। कर्मणि प्रयोगः यदा जायते तदानीं तु पुरुषवचनव्यवस्था अपि भवति। अतएव मया ग्रन्थः पठ्यते, ग्रन्थाः पठ्यन्ते, मया त्वं दृश्यसे इति एतादृशरीत्या तत्र पुरुषवचनव्यवस्था अपि तत्तदनुसारेण सिद्ध्यति इत्यनया रीत्या अयं सर्वोऽपि पाठः संग्रहेण भवतां कृते उक्तः। भवद्भिः अयं विषयः सम्यक्तया ज्ञातः गृहीतः इति मन्ये। अधुना शुभं भवतु। धन्यवादः।